കാവ്യലക്ഷ്മിയുടെ ശ്ലോതാക്കൾക്ക് നമസ്കാരം ഞാൻ ബമണൂർ ഇന്ന് അവതരിപ്പിക്കുന്നത് ഒരു ശ്രീരാമ സ്തോത്രമാണ് ആലാപനം ലക്ഷ്മി ടീച്ചർ കൃതാർത്ഥദേവന്ദനം ദിനേശവംശനന്ദനം രാമമീശ്വരം मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतातवाक्यकारिणं तपोवने विहारिणं करे सुचापधारिणम् नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकेशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गतिं निबद्धनिं न गपतिं दशास्यवं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोकर्षणम् नमामि राममीश्वरम् गतारिराज्यरक्षणम् प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणम् नमामि राममीश्वरम् हृताखिलाचलाभरम् स्वधामनी तदागरम् जगत्तमो नमामि मी रामीश्वरम् समाहितात्मना नरोरघूत्तमाष्टकम् पठन् निरन्तरम् भयं भवोद्भवम् न विन्दते इदम् समाहितात्मना पठन् निरन्तरम् भयम् भवोद्भवम् न विन्दते पढन्निरन्तरम् भयं भवोद्भवम् न विन्दते